ॐ श्रीपरमात्मने नमः अथैकादशोऽध्यायः अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलपत्राक्ष एवमे चाव्ययम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययं श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोऽथसहस्रशः नानाविधानि दिव्यानि नानाभरणाकृतीनि च पश्चादित्यान्वसूनुरुद्रान् अश्विनौ मरुतस्तथा बहुन्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्थं कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषां दिव्यं ददामि ते चक्षु पश्य मे सञ्जय उवाच एवमुक्त्वा ततो राजन्महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमहेश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्योगपदोत्थिता यदि भासदृशी सा भासस्तस्य महात्मनः तत्रैकस्तं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टोरुष्टरो माधञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथाभूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्तं ऋषिश्च सर्वानुरगांश्च दिव्यान् ऋषिश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वरविश्वरूप किरीटिनं गदिनं चक्रीणं च तेजोराशिं सर्वतो दीप्तिमन्तम् पश्यामि त्वां दुर्निरीक्षं समन्तात् दीप्ता नलार्कद्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तव्रियम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वां दीप्तुष हुताशवक्त्रम् पश्यामि त्वां दीप्त स्वतेजसा विश्वमिदं तपन्तं द्यावा प्रतिव, द्यावा द्यावापृथिव्योदमन्तरं हि व्याप्तं त्वयिकेन दिश्यश्च सर्वः दृष्ट्वाद्भुतं रूपमुग्रं तेदम् लोकत्रयं प्रगथितं महात्मन् अमे त्वां सुरसङ्घाविशन्ति केचिद्भिताप्राञ्जलय गृह्णन्ति स्वस्तीति उक्त्वा महर्षि सिद्धसङ्घास् स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्यावसवो ये च साध्या विश्वेश्विनौ मरुतश्चोष्मपाश्च गन्धर्वयक्षा सुरसिद्धसङ्घा भिक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहूरुपादं बहुदरं बहुदंष्ट्राकरालं। दृष्ट्वा लोका प्रव्यथितास्तथाहं नभस्पृशं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं विष्णु दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास अमी चत्वां धृतराष्ट्रस्य पुत्रास् सर्वैः सहैवावनिपालसङ्घैः भीष्मोद्रोडःसूतपुत्रस्तथासौ सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणाविशन्ति दंष्ट्राकरलानि भयानकानि केचित् विलग्नादशनान्तरेषु सन्दृश्यन्ते चूर्णे तैरुत्तमाङ्गैः यथा नदीनां बहवोम्बुवेगास् समुद्रमेवाभिमुखा द्रवन्ति तथा तवामे नरलोकवीरा विशन्ति वक्त्राण्यभि विज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्ध तथैव नाशाय विशन्ति लोकास्तवापि वक्त्राणि समृद्धवेगः लिलिह्यसेग्रसमानः समन्ताल्लोकान् समग्रान् वदन ऋज्वलद्भिः तेजोभिरापूर्य जगत्समग्रं वासस्तवोग्रा प्रतवन्ति विष्णो आख्याहिमेको भवानुग्रहरूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकाक्षयकृत्प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः कृतेऽपि त्वां न सर्वे एव स्थितः प्रत्यनिकेषु योधः तस्मात् त्वमुत्तिष्ठयशो लभस्व जित्वा शन्तृं भुङ्क्ष्व राज्यं समृद्धम् मयैवैते निहता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च पर्णं तथान्यानपि योधवीरान् मया हतांस्त्वं जहिमा व्यतिष्ठा युध्यस्वजेताशिरने सपत्नान् सञ्जय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटि नमस्कृत्वा भूय एवाह कृष्ण कृष्णं सगदगदम् भीतभीतप्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीत्या जगत्प्रहृष्यत्यनुरजते च नुरजते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च तेन न मिरन्महात्मन् गरीयसे ब्रह्मणोप्याधिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणस्त्वमस्य विश्वस्य परं निधानं वेत्तासि व्यद्यञ्जपरं च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणशशाङ्क प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्व पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्था दथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चावहासार्थमसत्कृतोऽसि विहारशय्या क्षणभोजनेषु एकोऽ वाप्यच्युत तत्क्षमक्षं तत्क्षामये त्वामहमप्रमेयम् पिताशिलोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीया न त्वत्समोऽस्त्यभ्यधिककुतोऽन्यो लोकत्रयेप्य प्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमेश पितेव पुत्रस्य सखेव सख्यु प्रियप्रियाया रहसि देव सोढुम् अदृष्टपूर्वं रशितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तं मिच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम् न वेदयज्ञाध्ययनैर्न ना दानैर्न च क्रियाभिर्नतपोभिरुग्रैः एवं नृपः शक्य अहं नृके द्रष्टुं त्वदन्येन कुरु प्रवीर माते व्यथामाच विमूढभावो दृष्ट्वा रूपं घोरमि द्रुङ्ममेदं पुनस्त्वम् तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः चेता प्रकृतिं गतः श्रीभगवानुवाच सुदूर्दर्शनमिदं रूपं दृष्टवानसि यन्म देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं तपसा न दानेन न चेज्यया शक्य एवं विधो द्रष्टुवानसीमां यथा भक्त्या त्वनन्यया अहमेवं विधोर्जुन अहमे ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्मकृन् मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः